ॐ जपाकुसुम संकाशं काश्यपेयं महारुतिं तमो अरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम संकाशं काश्यपेयं महारुतिं तमो अरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम संकाशं काश्यपेयं महारुतिं तमो अरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम संकाशं काश्यपेयं महारुतिं तमो अरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम संकाशं काश्यपेयं महारुतिं तमो अरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम संकाशं काश्यपेयं महारुतिं तमो अरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम संकाशं काश्यपेयं महारुतिं तमो अरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम संकाशं काश्यपेयं महारुतिं तमो अरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम संकाशं काश्यपेयं महारुतिं तमो अरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम संकाशं काश्यपेयं महारुतिं तमो अरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम संकाशं काश्यपेयं महारुतिं तमो अरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम संकाशं काश्यपेयं महारुतिं तमो अरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम संकाशं काश्यपेयं महारुतिं तमो अरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम संकाशं काश्यपेयं महारुतिं तमो अरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम संकाशं काश्यपेयं महारुतिं तमो अरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम संकाशं काश्यपेयं महारुतिं तमो अरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम संकाशं काश्यपेयं महारुतिं तमो अरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम संकाशं काश्यपेयं महारुतिं तमो अरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम संकाशं काश्यपेयं महारुतिं तमो अरिं सर्पापघ्नं
प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिं तमो अरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिं तमो अरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिं तमो अरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिं तमो अरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिं तमो अरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिं तमो अरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिं तमो अरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिं तमो अरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिं तमो अरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिं तमो अरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिं तमो अरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिं तमो अरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिं तमो अरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिं तमो अरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिं तमो अरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिं तमो अरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिं तमो अरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिं तमो अरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिं
तमो हरिं सर्वपापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम संकाशं काश्यपेयं महाद्युतिं तमो हरिं सर्वपापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम संकाशं काश्यपेयं महाद्युतिं तमो हरिं सर्वपापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम संकाशं काश्यपेयं महाद्युतिं तमो हरिं सर्वपापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम संकाशं काश्यपेयं महाद्युतिं तमो हरिं सर्वपापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम संकाशं काश्यपेयं महाद्युतिं तमो हरिं सर्वपापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम संकाशं काश्यपेयं महाद्युतिं तमो हरिं सर्वपापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम संकाशं काश्यपेयं महाद्युतिं तमो हरिं सर्वपापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम संकाशं काश्यपेयं महाद्युतिं तमो हरिं सर्वपापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम संकाशं काश्यपेयं महाद्युतिं तमो हरिं सर्वपापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम संकाशं काश्यपेयं महाद्युतिं तमो हरिं सर्वपापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम संकाशं काश्यपेयं महाद्युतिं तमो हरिं सर्वपापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम संकाशं काश्यपेयं महाद्युतिं तमो हरिं सर्वपापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम संकाशं काश्यपेयं महाद्युतिं तमो हरिं सर्वपापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम संकाशं काश्यपेयं महाद्युतिं तमो हरिं सर्वपापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम संकाशं काश्यपेयं महाद्युतिं तमो हरिं सर्वपापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम संकाशं काश्यपेयं महाद्युतिं तमो हरिं सर्वपापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम संकाशं काश्यपेयं महाद्युतिं तमो हरिं सर्वपापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम संकाशं काश्यपेयं महाद्युतिं तमो हरिं सर्वपापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम संकाशं
काश्यपेयं महाद्युतिं तमो हरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिं तमो हरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिं तमो हरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिं तमो हरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिं तमो हरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिं तमो हरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिं तमो हरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिं तमो हरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिं तमो हरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिं तमो हरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिं तमो हरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिं तमो हरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिं तमो हरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिं तमो हरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिं तमो हरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिं तमो हरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिं तमो हरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिं तमो हरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महाद्युतिं तमो हरिं सर्वपापघ्नं
प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महारुतिं तमो अरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महारुतिं तमो अरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महारुतिं तमो अरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महारुतिं तमो अरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महारुतिं तमो अरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महारुतिं तमो अरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महारुतिं तमो अरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महारुतिं तमो अरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महारुतिं तमो अरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महारुतिं तमो अरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महारुतिं तमो अरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महारुतिं तमो अरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महारुतिं तमो अरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महारुतिं तमो अरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महारुतिं तमो अरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महारुतिं तमो अरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महारुतिं तमो अरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महारुतिं तमो अरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम सङ्काशं काश्यपेयं महारुतिं
तमो हरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम संकाशं काश्यपेयं महाद्युतिं तमो हरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम संकाशं काश्यपेयं महाद्युतिं तमो हरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम संकाशं काश्यपेयं महाद्युतिं तमो हरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम संकाशं काश्यपेयं महाद्युतिं तमो हरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम संकाशं काश्यपेयं महाद्युतिं तमो हरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम संकाशं काश्यपेयं महाद्युतिं तमो हरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम संकाशं काश्यपेयं महाद्युतिं तमो हरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम संकाशं काश्यपेयं महाद्युतिं तमो हरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम संकाशं काश्यपेयं महाद्युतिं तमो हरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम संकाशं काश्यपेयं महाद्युतिं तमो हरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम संकाशं काश्यपेयं महाद्युतिं तमो हरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम संकाशं काश्यपेयं महाद्युतिं तमो हरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम संकाशं काश्यपेयं महाद्युतिं तमो हरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम् ॐ जपाकुसुम संकाशं काश्यपेयं महाद्युतिं तमो हरिं सर्पापघ्नं प्रणतो अस्मि दिवाकरम्